ज्ञानं सममलं लोकैकसिद्धं स्वयं इंद्रादित्य नराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मशिवस्वरूप हृदयं वन्दे सदा भास्करम् उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवननेत्रं नूत्नरत्नोपधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्द्यं सुन्दरं विश्वरूपम् नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शान्तः शान्तः शान्तिः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शान्तः शान्तः शान्तिः। अथ अरुणमन्त्रपाठः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करद्धिया वायुवश्वारश्मिपदयः मरीच्यात्मानो अद्रुहः देवी भुवनसूवरीः पुत्रवत्वाय मे सुत महानाम्नेर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः पुत्रवत्वाय मे सुत अपाश्निष्णिमपारक्षः अपाश्निष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितोहित वज्रं देवीरजितागुश्च भुवनं देवसूवरीः आदित्या नदितिं देवीं योनिनोर्ध्वमुदीशत शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती मातेव्योमसन्दृशी। ओम नमो नारायणाय भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। श्री पद्मिनी संज्ञा छायोषा समेत सवितृ सूर्य नारायण परब्रह्मणे नमः। ओम स्मृतिः प्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्मात् भुवनादधि तस्याः पाकविशेषेण स्मृतं कालविशेषणं न देवप्रभवात् काचित् अक्षय्य आत्स्यन्दते यथा तान्नद्योऽभिसमायन्ति सोरुस्सती न निवर्तते एवं नाना समुत्थानाः कालाः संवत्सरगुश्रिताः अनुषश्च महशश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधिसत्वः प्रदृश्यते पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगुं हि शिरो नानामुखे कृत्स्नं तदृतुलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितं त्वेव दिह्यते शुक्
शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यति जतन्ते अन्तो विश्वरूपे हनीद्यौरिवासि विश्वाहिमाया अवसि स्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात् एतद्वै संवत्सरस्य प्रियतमगुं रूपं योऽस्य महानर्थ उत्पत्स्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात्। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम साकञ्जानागुं सप्तथमाहुरेकजं षडुद्यमा ऋषयो देवजा इति तेषामिष्टानि विहितानि धामशः स्थात्रे रेजन्ते विकृतानि रूपशः कोनुमर्या अमिथितः सखा सखायमब्रवीत् जहाको अस्मदीशते यस्तित्याज सखिविदगुं सखायं न तस्य वात्स्यपि भागो अस्ति यदि गुं शृणोत्यलकगुं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति अर्तुरुतुनानुद्यमानः विननादाभिधावः षष्टिश्चत्रगुंशकावल्गाः शुक्लकृष्णौ च शाष्टिकौ सारागवस्त्रैर्जलदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत् प्रथमस्मृतः अमो नादयतेत्यन्यान् अमोघुश्च परिरक्षतः एता वाचः प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः। अर्तूनान्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेण वर्तते सह निजहन् पृथिवीगुं सर्वां ज्योतिष प्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानां निबोधत संवत्सरेणं कर्मफलं वर्षाभिर्ददतागुं सह अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेन व्यथयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषि या वै प्रजा भृग्गुष्यन्ते संवत्सरात्ता भृग्गुष्यन्ते याः प्रतितिष्ठन्ति संवत्सरे ताः प्रतितिष्ठन्ति वरुषाभ्य इत्यर्थः। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम अक्षदुःखोत्थितस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाद्गणन्नास्ति प्रभूणान्तन्निबोधत कनकाभानि वासागुंसि अहतानि निबोधत अन्नमश्नीतमुर्ज्मीत अहं वो जीवनप्रदः एता वाचः प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधून्वन्तोऽभिघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सहददृशेः अपध्वस्तैर्वस्तिवर्णैरिव विशिखासः कपर्दिनः अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्येव लोहिनी हेमतश्चक्षुषे विद्यातु अक्ष्णयोः क्षिपणोरिव दुर्भिक्षन्दो देवलोकेषु मनूनामुदकं गृहे एता वाचः प्रवदन्ति वैद्युतो यान्ति शैशिरीः ता अग्निः पवमाना अन्वयीक्षत इह जीविकामपरिपश्यन् तस्यैषा भवति इहेहवस्व तपसः मरुतः सूर्यत्वचः शर्म सप्रथा आवृणे। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम अतिताम्राणि वासागुंसि अष्टिवज्रिशतघ्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकच्चन विद्यते दिव्यस्यैका धनुरार्त्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ज्यामच्छिनत् स्वयं तदिन्द्रधनुरित्यर्थः।
यद्यम् अभ्रवर्णेषु चक्षते एतदेव श्रेयोर्बारुहस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरार्त्निः शिर उत्पिपेष सप्रवर्ग्यो भवतु तस्माद्यः सप्रवर्ग्येण यज्ञेन यजते रुद्रस्य सशिरः प्रतिदधाति नैनगुं रुद्र आरुको भवति एवं वेद। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम अत्योर्ध्वाक्षोतिरश्चात् शिशिरः प्रदृश्यते नैव रूपन्न वा सागुंसि न चक्षुः प्रतिदृश्यते अन्योन्यन्तु न हि गुस्रातः सतस्तद्देवलक्षणं लोहितोक्ष्णिशारशीर्ष्णिः सूर्यस्योदयनं प्रति त्वङ्करोषि न्यञ्जलिकां त्वङ्करोषि निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिति तस्मै सर्व अर्थवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति य एवं वेद स खलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामान् अभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुंशुमतिमतिष्ठतु यानः कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रश्यत्स्याधमन्तम् उपस्नुहितं नृमणामथद्रामिति एतयैवेन्द्रः सलावृक्या सह असुरान् परिवृश्चति पृथिव्यगुंशुमति तामन्वस्थितः संवत्सरो दिवञ्च नैवं विदुषाचार्य आन्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति भ्रश्यते स्वर्गाल्लोकात् इत्युरुतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वगुंस निर्वचनाः। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम आरोगो भ्राजः पटरः पतंगः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कश्यपोष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्पं कश्यपरोचनावतु इन्द्रियावत् पुष्कलं चित्रभानु यस्मिन् सूर्या अर्पिता सप्तसाकं तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कश्यपात् ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति भ्रस्ता कर्म कृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः अपश्यमहमेतान् सप्तसूर्यानिति पञ्चकर्णो वात्स्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रविक एव नौ कश्यप इति उभौ वेदयिते नहि शेकुमिव महामेरुं गन्तुम् अपश्यमहमेतत् सूर्यमण्डलं परिवर्तमानं गार्ग्यः प्राणत्रातः गच्छन्तमहामेरुम् एकञ्च जहतं भ्राजपटरपतङ्गा निहने तिष्ठन्ना तपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तान्हन्वेति पथभिर्दक्षिणावानु ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तर्त्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नाना सूर्याः सप्तहोतार अर्त्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राज अर्तून् करोति एतयैवावृता सहस्रसूर्यताया इति वैशम्पायनः तस्यैषा भवति यद्याव इन्द्रते शतगो शतं भूमिः हुतस्युः नत्वा वज्रिन् सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादृतूनां नाना सूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात ऊर्ध्वं तेषामेषा भवति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्य वा पृथिवी अंतरिक्षं सूर्य आत्मा जगतस्तस्थुषश्चेति ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्।
ఓం క్వేదమభ్రన్నివిశతే క్వాయగుం సంవత్సరో మిథః క్వాహ క్వేయం దేవరాత్రి క్వమాసా అర్తవశ్రితా అర్ధమాసా ముహూర్తా నిమేషాస్తుటిభిः సహ క్వేమా ఆపో నివిశంతే యదీతో యాంతి సంప్రతి కాలా అప్సు నివిశంతే आपः सूर्ये समाहिता अभ्राण्यपः प्रपद्यन्ते विद्युत् सूर्ये समाहिता अनवर्णे इमे भूमि इयञ्चासौ च रोदसी किग्स्विदत्रान्तराभूतं येने मे विधृते उभे विष्णुना विधृते भूमि इति वत्सस्य वेदना इरावती धेनुमतिः भूतं सूयभसिनी मनुषे दशस्ये व्यष्टभनाद्रोदसी विष्णवेते दाधर्थ पृथिवीमभितो मयूखैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्धारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणं पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं च तुं लोकं च पुण्यपापानाम् एतत् पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानन्तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युं पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्त्वद्ब्रह्मन् प्रब्रूहि यदि वेत्था सतो गृहान् कश्यपादुदिताः सूर्याः पापान् निर्घ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपाण्यपादकेशासः तत्र ते यो निजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमाना स्वकर्मभिः आशातिकाः कृमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद स खल्वैवं विद्ब्राह्मणः दीर्घश्रुतमो भवति कश्यपस्यातिथिः सिद्धगमनः सिद्धागमनः तस्यैषा भवति आयस्विन् सप्तवासवाः रोहन्ति पूर्वियारुहः ऋषिरः दीर्घश्रुतमः इन्द्रस्य घर्मो अतिथिरिति कश्यपः पश्यको भवति यत्सर्वं परिपश्यतीति सौक्ष्म्यात् अथाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेन यसुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् योध्यस्मज्जुहुराणमेनः भूयिष्ठान्ते नमौक्तिं विधेमेति ओं भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पंक्तिराधाश्च सप्तमः विसर्पे वाष्टमोऽग्नीनाम् एतेष्टौ वसवः क्षिता इति यथर्त्वेवाग्नेरर्चिर्वर्णविशेषाः नीलार्चिश्च पीतक आर्चिश्चेति अथवा योरेकादश पुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमाना व्यवदाताः याश्च वासुकि वैद्युताः रजताः परुषाः श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद सहोवाच व्यासः पाराशर्यः विद्युद्वधमेवाहं मृत्युमैच्छमिति न त्वकामगुं हन्ति य एवं वेद अथ गन्धर्वगणाः स्वानभ्राट् अंगारिर्बंभारिः हस्तस्वहस्तः कृशाणुर्विश्वावसुः मूर्धन्वान् सूर्यवर्चाः कृतिरित्येकादश गन्धर्वगणाः
देवाश्च महादेवाः रश्मयश्च देवागरगिरः नयनङ्गरो हि नस्ति य एवं वेद गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषि सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अथ निगतव्याख्याताः ताननुक्रमिष्यामः वराहवस्व तपसः विद्युन्महसो धूपयः श्वापयो गृहमेध आश्चेत्येते ये चेमेषिमिभिद्विषः पर्जन्याः सप्त पृथिवीमभिवरुषन्ति वृष्टिभिरिति एतयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमूल्लोकानभिवरुषन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावत शिवानः प्रदिशो दिशः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओं सहस्रवृदयं भूमिः परं व्योम सहस्रवृतु अश्विना भुज्यो न सत्या विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योम मिथुनन्ता तुर्यथुः पुत्रो बृहस्पति रुद्रः सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यतु विषुरूपे अहनीद्यौरिवस्थः विश्वाहि माया अवथस्वधावन्तौ भद्रावां पूषणा विहरातिरस्तु वास आद्यौ चित्रौ जगतो निधानौ द्यावा भूमि चरथः सगुं सखायौ तावश्विना रसभाश्वाहवं मे शुभस्पति आगतगुं सूर्यया सह त्युग्रोह भुज्युमश्विनोद मेघे रयिन्न कश्चिन्ममृवां अवाह तमोहधुर्नोभिरात्मन्वतेभिः अन्तरिक्षपृड्भिरपोदकाभिः तिस्रः क्षपस्त्रिरः तिव्रजद्भिः नासत्या भुज्युमोहथुः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरथैश्शतपद्भिः षडश्वैः सवितारं वितन्वन्तम् अनुबध्नाति शाम्बरः आपपूरुषम्बरश्चैव सवितारे पसो भवतु त्यगुं सुतृप्तं विदित्वैव बहुसोमगिरं वशी अन्वेति तुग्रो वक्रियान्तम् आयसूयान् सोमतृप्सुषु ससङ्ग्रामस्तमोद्योत्योतः वाचोगाः पिपाति ततु सतद्गोभिस्तव आत्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौ स्थो अश्विना ते एतेद्युः पृथिव्योः अहरहर्गर्भं दधाथे तयोरेतौ वत्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अह्नोऽग्निः ताम्रो अरुणः ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्मा च निहारश्च वृत्रस्योष्मा वैद्युतस्य निहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रि गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणं यद्रात्रौ रश्मयः यथा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणं प्रजयिष्णुः प्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तञ्चेति आदित्यः पुण्यस्य वत्सः अथ पवित्राङ्गिरसः ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्।
ఓం పవిత్రవంతః పరివాజమాసతే పితైషాం ప్రత్నోభిరక్షతి వ్రతం మహస్సముద్రం వరుణస్థిరో దధే ధీరా ఇచ్చే కుర్ధరుణేశ్వరభం పవిత్రం తే వితతం బ్రహ్మణస్పతే ప్రభుర్గాత్రాణి పర్యేషి విశ్వతః అతప్తతనూర్నతధామో అశ్నుతే శ్రుతా సైద్వహంతస్తత్సమాశత బ్రహ్మాదేవానాం असतः सद्ये ततक्षुः ऋषयः सप्तात्रिश्चयतु सर्वे त्रयो अगस्त्यश्च नक्षत्रैः शङ्कृतो वसन् अथ सवितुष्या वा श्वस्या वर्तिकामस्य अमीयवृक्षा निहिता स उच्च नक्तं ददृश्रे कुहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकषच्चन्द्रमा नक्षत्रमेति तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठकुं सर्वधातमं तुरं भगस्य धीमहि अपागूहत सविता त्रिभेनु सर्वान् दिवो अन्धसः नक्तन्तान्यभवन् दृशे अस्थियस्थना संभविष्यामः नाम नामैव नाम मे न पुंसकं पुमागुस्त्रियस्मि स्थावरोऽस्मि यथ जङ्गमः यजे यक्षयष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अनुबन्ध्यो अस्म्यहं विभुः स्त्रियः सतीः ता उमे पुगुंस आहुः पश्यत क्षण्वान्न विचेतदन्धः कविर्यः पुत्रस्य इमाचिकेता यस्ता विजानात् सवितुः पिता सतु अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रीवः प्रत्यमुञ्चतु तमजिह्वा असश्चत ऊर्ध्वमूलमवाक्छाखौ वृक्षयो वेद सम्प्रति न स जातु जनश्रद्धधियात् मृत्युर्मारयादितिः हसितगुं मृदितं गीतं वीणापणवलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्धिततु अतृष्यग्स्तृष्यध्यायतु अस्माज्जाता मे मिथो चरन्नु पुत्रो निर्वृत्या वै देहः अचेता यश्च चेतनः सतं मणिमविन्दतु सोऽनङ्गुलिरावयतु सोऽग्रीवः प्रत्यमुञ्चतु सोजिह्वो असश्चत नैतमृषिं विदित्वा नगरं प्रविशेत् यदि प्रविशेत् मिथौ चरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्नेरथं तिष्ठ एका आश्वमेकयोजनम् एकचक्रमेकधुरं वातध्राजिगतिं विभो नरिष्यति न व्यथते नास्याक्षो यातु सज्जति यच्छ्वेत आन्रोहिता गुश्चाग्नेः रथे युक्त्वाधितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्टये विगुंशत्या च तिसृभिश्च वहसे त्रिगुंशता च नियुद्भिर्वाय विहता विमुञ्च ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम आतनुष्व प्रतनुष्व उद्धमाधमसन्धम आदित्ये चन्द्रवर्णानां गर्भमाधेः यः पुमानो इतसिक्तगुं सूर्यगतं चन्द्रमसे रसंकृधि वारादञ्जनयाग्रेग्निं य एको रुद्र उच्यते असंख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निये मुरिन्न पाशिनः तथन्वेवता इहि मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा के चिन्निये मुरिन्न पाशिनः निधन्वैवतां इमि अणुभिश्च महद्भिश्च निघृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुको अग्निर्बिभ्राष्टिवसनः वायुश्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यों इन्द्रागच्छ हरिव आगच्छ मेधातिथे मेषवृषणश्वस्य मेने गौरावस्कन्दिन्नहल्यायै जार कौशिकब्राह्मण गौतमब्रुवाण अरुणाश्वा इह गताः वसवः पृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वास्ताम्ररथाः ताम्रवर्णास्तथासिताः दण्डहस्ताः खा दग्धतः इतो रुद्राः पराङ्गताः
उक्तगुस्थानं प्रमाणं च पुरहित बृहस्पतिश्च सविता च विश्वरूपैरिह गतां रथेनोदकवर्त्मना अप्सुषा इति तद्वयोः उक्तो वेषो वा सागुंसि च कालावयवानामितः प्रतीज्य वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रौहिणो मीमागुंसाञ्चक्रे तस्यैषा भवति वाश्रेव विद्युदिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। अपक्रामत गर्भिण्यः ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। यथा स्थानं गर्भिण्यः ओं योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामा पशूनां मा मम प्राणानादायोदगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामा पशूनां मा मम प्राणानादायास्तंगाः असौ य आपूर्यते स सर्वेषां भूतानां प्राणैरापूर्यते मामे प्रजायामा पशूनां मा मम प्राणैरापूरिष्ठः असौ यो पक्षीयते स सर्वेषां भूतानां प्राणैरपक्षीयते मामे प्रजायामा पशूनां मा मम प्राणैरपक्षेष्ठः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मा मम प्राणैरपप्रसृपतमोत्सृपत इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मा मम प्राणैरपप्रसृपतमोत्सृपत इम अर्तवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मा मम प्राणैरपप्रसृपतमोत्सृपत अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मा मम प्राणैरपप्रसृपमोत्सृप इदमः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मा मम प्राणैरपप्रसृपमोत्सृप इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मा मम प्राणैरपप्रसृपमोत्सृप ओं भूर्भुवस्वः एतद्वो मिथुनं मानो मिथुनगौरीढवम् ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम अथादित्यस्याष्टपुरुषस्य वसूनामादित्यानागुस्थाने स्वतेजसा भानि रुद्राणामादित्यानागुस्थाने स्वतेजसा भानि आदित्यानामादित्यानागुस्थाने स्वतेजसा भानि सतागुं सत्यानाम् आदित्यानागुस्थाने स्वतेजसा भानि अभिधून्वतामभिघ्नताम् वातवतां मरुताम् आदित्यानागुस्थाने स्वतेजसा भानि प्रभूणामादित्यानागुस्थाने स्वतेजसा भानि विश्वेशान् देवानाम् आदित्यानागुस्थाने स्वतेजसा भानि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेजसा भानि ओं भूर्भुवस्वः रश्मयो वो मिथुनं मानो मिथुनगुं रेढ्वम् ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्।
ओम आरोगस्य स्थाने स्वतेजसा भानि भ्राजस्य स्थाने स्वतेजसा भानि पटलस्य स्थाने स्वतेजसा भानि पतंगस्य स्थाने स्वतेजसा भानि स्वर्णरस्य स्थाने स्वतेजसा भानि ज्योतिषीमतस्य स्थाने स्वतेजसा भानि विभासस्य स्थाने स्वतेजसा भानि कश्यपस्य स्थाने स्वतेजसा भानि ओम भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनगुं रेड्ढवम् ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम अथवा योरेकादश पुरुषस्येकादश स्त्रीकस्य प्रभ्राजमानानागोरुद्राणागुस्थाने स्वतेजसा भानि व्यवदातानागोरुद्राणागुस्थाने स्वतेजसा भानि वासुकिवैद्युतानागोरुद्राणागुस्थाने स्वतेजसा भानि रजतानागोरुद्राणागुस्थाने स्वतेजसा भानि परुषाणागोरुद्राणागुस्थाने स्वतेजसा भानि श्यामानागोरुद्राणागुस्थाने स्वतेजसा भानि कपिलानागोरुद्राणागुस्थाने स्वतेजसा भानि यतिलोहितानागोरुद्राणागुस्थाने स्वतेजसा भानि ऊर्ध्वानागोरुद्राणागुस्थाने स्वतेजसा भानि अवपतन्तानागोरुद्राणागुस्थाने स्वतेजसा भानि वैद्युतानागोरुद्राणागुस्थाने स्वतेजसा भानि प्रभ्राजमानीनागोरुद्राणीनागुस्थाने स्वतेजसा भानि व्यवदातीनागोरुद्राणीनागुस्थाने स्वतेजसा भानि वासुकिवैद्युतीनागोरुद्राणीनागुस्थाने स्वतेजसा भानि रजतानागोरुद्राणीनागुस्थाने स्वतेजसा भानि परुषाणागोरुद्राणीनागुस्थाने स्वतेजसा भानि श्यामानागोरुद्राणीनागुस्थाने स्वतेजसा भानि कपिलानागोरुद्राणीनागुस्थाने स्वतेजसा भानि अधिलोहितीनागोरुद्राणीनागुस्थाने स्वतेजसा भानि ऊर्ध्वानागोरुद्राणीनागुस्थाने स्वतेजसा भानि अवपतन्तीनागोरुद्राणीनागुस्थाने स्वतेजसा भानि ओम भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रेड्ढवम् ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम अथाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेजसा भानि जातवेदस उपदिश्यस्य स्थाने स्वतेजसा भानि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसा भानि अजिरा प्रभव उपदिश्यस्य स्थाने स्वतेजसा भानि वैश्वानरस्यापरदिश्यस्य स्थाने स्वतेजसा भानि नर्यापस उपदिश्यस्य स्थाने स्वतेजसा भानि पंक्तिराधस उदग्दिश्यस्य स्थाने स्वतेजसा भानि विसर्पिण उपदिश्यस्य स्थाने स्वतेजसा भानि ओम भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगुं रेड्ढवम् ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम दक्षिणपूर्वस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्य विसर्पे नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादे नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिश्य विषादे नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि शतक्रतविद्येते ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम इंद्रघोषा वो वसभिः पुरस्तादुपदधतां मनोजवसो वः पितृभिर्दक्षिणत उपदधतां प्रचेता वो रुद्रैः पश्चादुपदधतां विश्वकर्मा व आदित्यैरुत्तरत उपदधतां त्वष्टा वो रूपैरुपरिष्टादुपदधतां संज्ञानं वः पश्चादिति आदित्यः सर्वोऽग्न्यः पृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवाह्यग्ने एवा हि वायो एवा हि इंद्र एवा हि पूषन् एवा हि देवाः ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करद्धया भाइवश्वारश्म्यपतयः मरीत्स्यात्मानो अद्रुहः देवीर्भुवनसूपरिः पुत्रवत्वाय मे सुत महानाम्नेर्महामानाः महसो महसस्वः देवीः पर्जन्यसूपरिः पुत्रवत्वाय मे सुत अपाश्निष्णिमपारक्षः अपाश्निष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितोहित वज्रं देवीरजीतागुश्च भुवनं देवसूपरीः आदित्यानदितिं देवीं
योनिनोर्ध्वमुदीशत भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती माधेव्यो मसन्दृशी ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओं योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वाग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोकाप्सु प्रतिष्ठिताः तदेशाभ्यनुक्ता अपागुं रसमुदयगुं सन् सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः तमो गृह्णाम्युत्तममिति इमे वै लोका अपागुं रसः ते मुष्मिन्नादित्ये समाभृताः जानुदग्नेमुत्तरवेदीं खात्वा अपां पूरयित्वा गुल्फदघनं पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सद्गुस्तीर्य तस्मिन् विहायसे अग्निं प्रणयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्धस्म वा आहुष्यण्डिलाः कमग्निञ्चिनुते सत्रियमग्निञ्चिन्वानः संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वानः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नाचिकेतमग्निञ्चिन्वानः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्रियमग्निञ्चिन्वानः ब्रह्म प्रत्यक्षेण कमग्निञ्चिनुते वैश्वसृजमग्निञ्चिन्वानः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुभाक्यमाशुमग्निञ्चिन्वानः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते
इममारुणकेतुकमग्निं चिन्वान इति य एवासौ इतश्चामुतश्चाव्यतिपाति तमिति यो अग्नेर्मिथो या वेद मिथुनवान् भवति आपो वा अग्नेर्मिथो या मिथुनवान् भवति य एवं वेद ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम आपो वा इदमासन् सलिलमेव स प्रजापतिरेकः पुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्तत इदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेशाभ्यनुक्ता कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीतु सतो बन्धुमसति निरविन्दन् हृदि प्रतीश्य कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेद सतपोतप्यत सतपस्तप्त्वा शरीरमधूनुत तस्य यन्मागुं समासीतो ततो ऋणाः केतवो वातरशना ऋषय उदतिष्ठन् ये नखाः ते वैखानसाः ये वालाः ते वालखिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीत् मम वै त्वं मागुंसा समभूत् नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठतु तमब्रवीत् त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति स इत आदायापः अंजलिना पुरस्तादुपादधात् एवाह्येवेति तत आदित्य उदतिष्ठतु सा प्राचीदिगो अथारुणः केतुर्दक्षिणत उपादधात् एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणादिगो अथारुणः केतुः पश्चादुपादधात् एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीदिगो अथारुणः केतुरुत्तरत उपादधात् एवाहीन्द्रेति ततो वा इंद्र उदतिष्ठतु सोदीचीदिगु अथारुणः केतुर्मध्ये उपादधात् एवाहि पूषण्डिति ततो वै पूषोदतिष्ठतु सेयन्दिगु अथारुणः केतुरुपरिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्याः पितरः गन्धर्वाप्सरसश्चोदतिष्ठन् सोर्ध्वादिकु या विप्रुषो विपरापतन् ताभ्यो सुरा रक्षागुंसि पिशाचाश्चोदतिष्ठन् तस्मात् ते पराभवन् विप्रभ्यो हिते समभवन् तदेशाभ्यनुक्ता आपोह यद्बृहतेर्गर्भमायन्नु दक्षं दधाना जनयन्ति स्वयंभुं तत इमेध्यसृज्यन्त सर्गाः अद्भ्यो वा इदगुं समभूत् तस्मादिदगुं सर्वं ब्रह्म स्वयंभुविति तस्मादिदगुं सर्वगुं शिथिलमिवा ध्रुवमिवा भवतु प्रजापतिर्वावततु आत्मनात्मानं विधाय तदेवानुप्राविशतु तदेशाभ्यनुक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा अर्थस्य आत्मनात्मानमभिसंविवेशेति सर्वं हे वेदमाप्त्वा सर्वमवरुध्य तदेवानुप्रविशति य एवं वेद। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागम रूपाणि मेघो विद्युत् स्तनयित्नुर्वृष्टिः तान्येवावरुन्धे आतपति वर्ष्या गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवर्चस्या आपः मुखत एव ब्रह्मवर्चसमवरुन्धे तस्मान् मुखतो ब्रह्मवर्चसितरः कूप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्मात् दक्षिणोऽर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावरा
प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठति वहन्तिर्गृह्णाति ता उत्तरतोपदधाति ओजसा वा एता वहन्तिरिवोद्गतिरिव आकूजतिरिव धावन्ति ओज एवास्योत्तरतो दधाति तस्मादुत्तरोर्ध ओजस्वितरः संभार्या गृह्णाति तामध्य उपदधाति इयं वै संभार्याः अस्यामेव प्रतिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपदधाति असौ वै पल्वल्याः अमुष्यामेव प्रतिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्भ्यो अन्नं जायते तदवरुन्धे तं वा एतमरुणाः केतवो वातर्षणा ऋषयो चिन्वन् तस्मादारुणकेतुकः तदेशाभ्यनुक्ता केतवो अरुणासश्च ऋषयो वातर्षणाः प्रतिष्ठागुं शतधा हि समाहितासो सहस्रधाय समिति शतशश्चैव सहस्रशश्च प्रतिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओम जानुदग्धैमुत्तरवेदीं खात्वा अपां पूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वाव अस्ति यावदेततु यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेव मेधमवरुन्धे अथो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिया इति भाइवश्वारश्मिपदयः लोकं पृणच्छिद्रं पृण यास्तिस्रः परमजाः इन्द्रघोषा वो वसुभिरेवाह्येवेति पञ्चचितय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चनुते लोकं प्रणया द्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओम अग्निं प्रणयोपसमाधाय तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विते अधः स्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निरित्यननुषङ्गं मन्यामहे नाना वा एतेषां वीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वानः कमग्निं चिनुते सावित्रमग्निं चिन्वानः कमग्निं चिनुते नाचिकेतमग्निं चिन्वानः कमग्निं चिनुते चातुर्होत्रियमग्निं चिन्वानः कमग्निं चिनुते वैश्वसृजमग्निं चिन्वानः कमग्निं चिनुते उपानुभाग्यमाशुमग्निं चिन्वानः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वान इति वृषा वा अग्निः वृषाणौ सग्स्फालयेत् हन्येत आस्य यज्ञः तस्मान्नानुषज्यः सोत्तरवेदिषु क्रतुषु चिन्वीत उत्तरवेद्या गुह्यग्निश्चीयते प्रजाकामश्चिन्वीत प्राजापत्याः प्रजावान् भवति प्रजाकामश्चिन्वीत प्राजापत्यो वा एषोऽग्निः प्राजापत्याः प्रजाः प्रजावान् भवति य एवं वेद पशुकामश्चिन्वीत संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निं चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वेत आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेद आमयावी चिन्वीत आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अभिचरग्गुश्चिन्वीत वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति स्तृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवर्चसकामः स्वर्गकामश्चिन्वीत
एतावद्वावास्ति यावदेततु यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वर्षति न धावेत् अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सु मूत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसन स्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यं वाधितिष्ठेतु एतस्याग्नेरनभ्यारोहाय न कूर्मस्याश्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निं चिनुते यौ चैनमेवं वेद ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओम इमानुकं भुवनासीषधेम इंद्रश्च विश्वे च देवाः यज्ञञ्च नस्तन्वञ्च प्रजाञ्च आदित्यैरिन्द्रः सहसीषधातु आदित्यैरिन्द्रः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभव जमामुहुः सुखादेन्दुः खनिधनाम् प्रतिमुञ्चस्व स्वां पुरं मरीचयस्वायं भुवाः ये शरीराण्यकल्पयन् ते ते देहं कल्पयन्तु मा च ते ख्यास्मतीरिषतु उत्तिष्ठत मा स्वप्ता अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तृप्तासः सूर्येण सयुजोषसः युवासुवासाः अष्टाचक्रा नवद्वारा देवानां पूरयोध्या तस्यागुं हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा संपरिवृतां पुरगुं हिरण्मयीं ब्रह्मा विवेशा पराजिता पराङ्यत्यज्यामयी पराङ्यत्यनाशकी इह चामुत्र चान्वेति विद्वान् देवासुरानुभयान् यत्कुमारी मन्द्रयते यद्योषित् यत्मतिव्रता अरिष्टं यत्किञ्च क्रियते अग्निस्तदनुवेधति अश्रुता सश्रुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्च ऋषिभिरदात् पृश्निभिः अपेतवीतविच सर्पतातः ये त्रस्थपुराणा ये च नूतनाः अहोभिरद्भिरक्तभिर्व्यक्तम् यमो ददात्ववसानमस्मै भ्रुमणन्तु नृपात्वर्यः अकृष्टाये च कृष्टजाः कुमारीषु कनीनीषु जारिनीषु च ये हिताः रेतः पीता आण्डपीताः अङ्गारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अधो यद्ब्रह्मविलभं पितॄणाञ्च यमस्य च वरुणस्याश्विनोरग्नेः मरुताञ्च विहायसां कामप्रयवणं मे अस्तु सख्ये वास्मि सनातनः इति नाको ब्रह्मश्रवो रायोधनं पुत्रानापो देवीरिहाहिता ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओं विशीर्ष्णीं गृध्रशीर्ष्णीं च अपेतो निरुतिगुंहतः परिबाधग्गुश्वेतकुक्षं निजङ्घगुं शबलोदरं सतान् वात्स्याय यासः अग्ने नाशय सन्दृशः ईर्ष्यासूये बुभुक्षा मन्युं कृत्याञ्च दीधिरे रथेन किगुं शुकावता अग्ने नाशय सन्दृशः ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओं पर्जन्याय प्रगायत दिवस्पुत्राय मेढुषे सनो यवसमिच्छतु इदं वचः पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोता मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुपिप्पला ओषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यः पुरुषीणाम् ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् ओं पुनर्मामयित्वेन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमा पुनर्द्रविणमयितुमा यन्मेद्यरेतः पृथिवीमस्कानो यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे
దీర్ఘాయుత్వాయ వర్చసే యన్మే రేతః ప్రసిచ్యతే యన్మ ఆజాయతే పునః తేన మామృతం కురు తేన సుప్రజసం కురు. ఓం భాస్కరాయ విద్మహే మహాద్యుతికరాయ ధీమహి తన్నో ఆదిత్యః ప్రచోదయాత్. ఓం అభ్యస్తిరోధా జాయత తవ వైశ్రవణః సదా తిరోధైః సపత్నాన్నః ఏ అపోష్ణంతి కేచన త్వాష్ట్రీం మాయాం వైశ్రవణః రథగుం సహస్రబంధురం పురుశ్చక్రగుం సహస్రాశ్వం ఆస్థాయాయాహినో బలిం యస్మై భూతాని బలిమావహంతి ధనంగావో హస్తి హిరణ్యమశ్వాను అసామసుమతౌ యజ్ఞయస్య శ్రియం బిభ్రతోన్న ముఖేం విరాజం సుదర్శనే చక్రౌంచే చ మైనాగే చ మహాగిరౌ సతద్వాట్టారగమంత సగుంహార్యన్నగరంతవ ఇతి మంత్ర ఆహ కల్పోత ఊర్ధ్వం యది బలిగుం హరేతు హిరణ్యనాభయే వితుదయే కౌబేరాయాయం బలి సర్వభూతాధిపతయే నమ ఇతి అథ బలిగుం హృత్వోపతిష్ఠేత క్షత్రం క్షత్రం వైశ్రవణః బ్రాహ్మణా వయగ్గుస్మః నమస్తేస్తు మామాహిగుంసి అస్మాత్ ప్రవిశ్యాన్న మధ్యేతి అథ తమగ్నిమాదధీత యస్మిన్నే తత్కర్మ ప్రయుంజీత తిరోధా భూః తిరోధా భువః తిరోధా స్వః తిరోధా భూర్భువస్వః సర్వేషాం లోకానామాధిపత్యే సీదేతి అథ తమగ్నిమింధీత యస్మిన్నే తత్కర్మ ప్రయుంజీత తిరోధా భూస్వః తిరోధా భువస్వః తిరోధా స్వస్వః తిరోధా భూర్భువస్వస్వః యస్మిన్నస్య కాలే సర్వా ఆహుతిర్హుతా భవేయుః అపి బ్రాహ్మణముఖేన తస్మిన్నహః కాలే ప్రయుంజీత పరసుప్తజనాద్వేపి మాస్మ ప్రమాద్యంతమాధ్యాపయేత్ సర్వార్థాః సిద్ధ్యంతే య ఏవం వేద క్షుధ్యన్నిదమజానతాం సర్వార్థాన సిద్ధ్యంతే యస్తే విఘాతుకో భ్రాత మమాంతర్హృదయే శ్రితః తస్మా ఇమమగ్రపిండం జుహోమి సమేర్థాన్ మా వివధేత్ మయి స్వాహ రాజాధిరాజాయ ప్రసహ్య సాహినే నమో వయం వై శ్రవణాయ కుర్మహే సమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో వైశ్రవణో దదాతు కుబేరాయ వైశ్రవణాయ మహారాజాయ నమః. కేతవో అరుణాసశ్చ ఋషయో వాతరశనాః ప్రతిష్ఠాగుం శతధాహి సమాహితాసో సహస్రధాయసం శివానుష్యంతమా భవంతు దివ్యా ఆప ఓషధయః సుమృడీకా సరస్వతి మాతే వ్యోమసందృశి. ఓం భాస్కరాయ విద్మహే మహద్యుతికరాయ ధీమహి తన్నో ఆదిత్యః ప్రచోదయాత్. ఓం సంవత్సరమేతద్వ్రతం చరేత్ ద్వౌ వా మాసౌ నియమః సమాసేన తస్మిన్ నియమ విశేషః త్రిశ్రవణముదకోపస్పర్శి చతుర్థకాలపానభక్త స్యాత్ అహరహర్వా భైక్షమశ్నీయాత్ ఔదుంబరేభిః సమిద్భిరగ్నిం పరిచరేత్ పునర్మామైత్వింద్రియమిత్యేతేనానువాకేన ఉద్ధృత పరిపూతాభిరద్భిః కార్యం కుర్వేత అసంచయవాన్ అగ్నయే వాయవే సూర్యాయ బ్రహ్మణే ప్రజాపతయే చంద్రమసే నక్షత్రేభ్యః ఋతుభ్యః సంవత్సరాయ వరుణాయారుణాయేతి వ్రతహోమాః ప్రవర్గ్యవదాదేశः అరుణాః కాండఋషయः అరణ్యే ధీరన్ భద్రం కర్ణేభిరితిద్వే జపిత్వా మహానామ్నేభిరుదగగుం సగ్స్పర్శ్య తమాచార్యో దద్యాత్ శివానుష్యంతమేత్యోషధీరా లభతే సుమృడీకేతి భూమిం ఏవమపవర్గే ధేనుర్దక్షిణ కగుం సంవాసశ్చ క్షౌమం అన్యద్వా శుక్లం యథాశక్తి వా ఏవగ్గుస్వాధ్యాయ ధర్మేణ అరణ్యే ధీయీత తపస్వీ పుణ్యో భవతి తపస్వీ పుణ్యో భవతి. ఓం భాస్కరాయ విద్మహే మహద్యుతికరాయ ధీమహి తన్నో ఆదిత్యః ప్రచోదయాత్. ఓం భూర్భువస్వః. ఓం నమో నారాయణాయ. శ్రీ పద్మినీ సంజ్ఞా ఛాయోషా సమేత సవితృ సూర్య నారాయణ పరబ్రహ్మణే నమః. అష్టాంగ నమస్కారం సమర్పయామి నమః. ఓం భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైస్తుష్టువాగో సస్తనూభిః యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాః స్వస్తి నః పూషా విశ్వవేదాః స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దధాతు.
ओम शांत शांत शांति। ओम आभर्गेर्भर्यदतो न ऊनमाप्याय हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अथ ते स्याम ब्रह्म प्रावादिष्वतन्नो माहासीत्। ओम शांत शांत शांति। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। ओम सूर्यं सुंदरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकसिद्धं स्वयं इंद्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मशिवस्वरूपहृदयं वन्दे सदा भास्करम् उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवननेत्रं नूत्नरत्नोपधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्द्यं सुन्दरं विश्वरूपं सर्वं श्री जगदम्बिकार्पणमस्तु जगदम्बार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि। सर्वं जगदम्बार्पणमस्तु।